श्रीरामाय नमः श्रीरामसहस्रनामस्तोत्रम् विनियोगः अस्य श्रीरामसहस्रनाममालामन्त्रस्य विनायकऋषिः अनुष्कृच्छन्दः श्रीरामो देवता महावीश्वरिबीजम् गुणभिन्निर्गुणो महानिर्शक्तिः सच्चिदानन्दविग्रह इति कीलकम् श्रीरामप्रीत्यभेदपे विनियोगः धनम् लोकाभिराङ्गणरङ्गीयम् राजीवनेत्रं रघुवंशनाथम् कारुण्यरूपं करुणाकरम् श्रीरामचन्द्रम् शरणं प्रपद्ये स्तोत्रम् राजीवलोचनः श्रीमां श्रीरामो भद्रः सदाचारो राजेन्द्रो जानकीपतिः अग्रगण्यो वरेण्यश्च वरः परमेश्वरः जनार्णोजितामित्रः पराधैकप्रयोजनः विश्वामित्रप्रियोन्तः शत्रुजिच्छत्रुतापनः सर्वज्ञः सर्वदेवादिः शरण्यो वा ज्ञानभाव्यो परिच्छेद्यो वात्मी सत्यव्रत शुचिः ज्ञानगम्यो दृढप्रज्ञः सर्वम् सीततापवान् जृतिमानात्मवान् वीरोर्जितक्रोधो निमर्दनः विश्वरूपो विशालाक्षः प्रभु परिदृढो दृढः ईशः खड्गधरः श्रीमान् कौसलेयो न सूर्यकः विपुलां सो परमेष्टी परायणः सत्यव्रतः सत्यसन्धो गुरुः परम् धार्मिकः लोकभ्यो लोक लोकात्मा लोक कृत्परः अनादिर्भगवान् सेव्यो जितमायो रभूत्वा रामोदयाकरो दक्षः सर्वज्ञः सर्वपावनः ब्रह्मण्यो नीतिमान्योक्ता सर्वदेवमयोहरिः सुन्दरः पीतवासाश्च सूत्रकारः पुरातनः सौम्यो महर्षि पूजन्ती सर्वज्ञः सर्वकोविदः कविः सुप्रीमवरः सर्वपुण्याधिकप्रदः भाव्योजितारिषड्वर्गो महोतरुधनाशनः सुकीर्तिरादिपुरुषः कान्तः पुण्यकृताघ अकल्मश्चतुर्बाहुः सर्वासो दुरासतः स्मृतिभाषे निवृत्तात्मा सति मान् वीर्यमान् प्रभुः धीरो दान्तो घर्ष्यामः आध्यात्मयोगलिलयः स्वमनालक्ष्मणाग्रजः सर्वतीर्थमयः शूरः सर्वयज्ञफलप्रवः यज्ञरूपी यज्ञेषु जरामरणवर्जितः वर्णाश्रमकर्मर्णीशत्रुजितपुरुषोत्तमः प्रतिष्ठाता परमात्मा परात्परः प्रमाणभूतो दुर्गेयः पुनः परपुरञ्जयः अनन्तदृष्टिरानन्दो धनुर्वेदो धनुर्धरः गुणागरु गुणश्रेष्ठः सच्चिदानन्दविग्रहः न्द्यो महाकायो विश्वकर्मा विशालपः वेतात्मा गीतरागस्तपस्वीशो जनेश्वरः कल्याणप्रकृतिः कल्पः सर्वेषः सर्वकामकः अक्षयः पुरुषः साक्षी केशवः पुरुषोत्तमः लोकाध्यक्षो महामायो विभीषणवरप्रदः आनन्दविग्रहो ज्योतिर्हन्मप्रभुरव्ययः राजिश्रु सहनुभोक्ता सत्यवादी बहुश्रुतः सुखदः कारणं कर्ता भवबन्धविमोचनः देवचूडामणिता ब्रह्मण्यो ब्रह्मवर्धनः संसारोत्तरभू रामः सर्वदुःखविमोक्षकृतः विद्वत्तमो विश्वकर्ता विश्वहर्ता च विश्वकृत नित्यो नियतकल्याण सीताशोकविनाशकृत कातुत्स्थः पुण्डरीतांशो विश्वामित्रभयापः मरीचमथनो रामो विराधवधपण्डितः सुस्वप्ननाशनो रम्यः कीकीलदशाधिपः महाधनुर्महाकायो भीमो पराक्रमः तत्त्वस्वरूपी तत्त्वज्ञस्तत्त्ववादि सुविक्रमः भूतात्मा भूतकृत्स्वामी कालजानी महापटुः अनिर्मिण्यो गुणग्राही निष्कलङ्कः कलङ्कः स्वभावभद्रशत्रुघ्नः केशवः स्थाणुवेश्वरः भूतादिः शम्भुरा नित्यः स्थविष्ठ शाश्वतो ध्रुवः कवची कुण्डली चक्री खड्गीभक्तजनप्रियः अमृत्युर्जन्मरहितः सर्वजित् सर्वभूचरः अनुत्तमो प्रमीयात्मा सर्वा निर्गुणसागरः समः समात्मा सम् रूचताम् कुटमण्डितः अजेयः सर्वभूतात्मा विश्वत्सेनो महातपा लोकाध्यक्षो महाबाहुमृदो वेद सहिष्वः सद्गतिः शासा विश्वयोनिर्महातिः अतीन्द्र ऊर्जितः प्रांशुपेदो वामनुबली धनुर्वेदो विधाता च ब्रह्मा विश्वस्य शङ्करः हंसो मरीचिर्गोविन्दो रत्नगर्भो महामतिः व्यासो वाचस्पतिः सर्वधर्पितासुरमर्दनः न्द्रकीवल्लभूजः प्रकटः प्रीतिवर्धनः सम्भौ केन्द्रियो विद्यो निर्देशो जामवत्प्रभुः मनो मथनो व्यापि विश्वरूपो निरञ्जनः नारायणोऽ भजकायु प्रीतिवर्धनः नैकरूपो जगन्नाथः स्वरकार्यहितः स्वभू जितक्रोधो जिता रातिः प्रवगाधिपराजः वसुलः सुभुजो नैक मायो भाव्य प्रमोदनः चण्डासुः सिद्धिरः कल्पः करणागतवत्सलः आगतो लोगहर्ता च मन्त्रज्ञो मन्त्रभावनः सौमित्र्यवत्सलो धुर्यो व्यक्ताव्यक्तस्वरूप वसिष्ठो ब्राह्मणिः श्रीमान् अनुकूलः प्रियं वनः अतुलः सात्विको धीरः शरासनविषारदः ज्येष्ठः सर्वगुणोपेतः शक्तिमान् सार्घकान्तकः का वैकुण्ठः प्राणिनाम् प्राणः कमठः कमलापतिः गोवर्धनधरो मत्स्य रूपः कारुण्यसागरः कुम्भकर्णकमेता च कोऽपि गोपालसंवृतः मायापि व्यापको व्यापीरैरुकीयमलापः पिनाकमग्रो वन्द्यः समर्थो गरुडध्वजः लोकत्रयाश्रयो लोकचरितो भरताव्रजः श्रीधर सद्गतिर्लोकः साक्षी नारायणो बुधः मनुमे मनोरूपी पूर्णः पुरुषपुङ्गमः यन् श्रेष्ठो यदुपतिर्भूतावासः सुविक्रमः तेजो धनुधराधारश्चतुर्मोर्तिर्महानिधिः ो नित्यः शान्तो भगवन्दितः शब्दादियोगभीरात्मा कोमलाङ्गः प्रजागरः लोकगर्भशेषायि क्षीराफेलयो मलः आत्मयो निरदीनात्मा सहस्राक्षः सहस्रपाद अमृता गर्भो निवृत्त क्षी विहाय सगतिः कृमुदो भूतावासः कमलोचनः श्रीवत्सः सीवासो वीरः लक्ष्मणाग्रजः लोकाभयाम् लोकारिमर्दनः सेवकप्रियः सनातनकम् मेघ्यामलो राक्षसान्तकृत दिव्यायुधः श्रीमान् भूदेव भूदेववन्द्यो जनकप्रियकृतप्रतितामः सात्विकः सत्यः सत्यसन्धविक्रमः सुव्रतः सुलभः सूक्ष्मः सुभूषः सुखदः सुधी तामोदरोचारङ्गी वामनो मधुराधिपः देवकीनन्दनः शौरिः शूरः कैटभवर्दनः सप्तकालप्रभेदा च मृत्रवंशप्रवर्धनः कालस्वरूपी कालात्मा कालः कल्याणतः कविः सम्मत्सरितुः पक्षो जयनं दिवसो युगः सव्यो वित्तो निर्लेपः सर्वव्यापीकुलः अनादन सर्वोकबूठ्यो निरामय रसूरस्य सारथ्यो लोकसारो रहात्मकुखाति विद्या राशि परमगोच शेषो विशेषो विगतकमशोरगुनायक वर्णश्रेष्ठो वर्ण बाह्यो वर्ण्यो वर्णगोज कर्मस्याक्षमर श्रेष्ठो देवदेवः सुखप्रलः देवाभिदेव देवर्षिर्देवासुर नमस्कृतः सर्वदेवमयश्चक्रे सारम् पाणि लघुत्तमः मनोबुद्धिरहङ्कारः प्रकृतिः पुरुषोऽव्ययः अहल्या स्वामी पितृभक्तो वनप्रदः न्यायो न्यायी नैः श्रीमान्नयो नग धृ लक्ष्मीविश्वं हरा भर्ता देवेन्द्रो बलिमर्दनः वाणारिमर्दनो यज्ज्वालुत्तमोपुरिसेतः देवाग्रणीः तत्परह परमः परः सामगेयः प्रियो कूरः सुलोचनः पुण्यः पुण्याधिकपूर्वः पूर्वः पूरै कारणिः जयः कल्मषत्वान्तप्रभञ्जनविभामसुः अव्यक्तलक्षणो व्यक्तो दशास्य द्विपकेसरी कलादिः कलानाथु कमलानन्दवर्धनः जयी जितादिः सर्वादिः शौणो भवमञ्जनः अलङ्कारिष्णुः अचलो रोचिष्णो विक्रमोत्तमः आशुः शब्दपतिः शब्दा गोचरो रञ्जनो रघुः निःशब्दः प्रणवो मालिस्थूलः सूक्ष्मो विलक्षणः आत्मयो निरयो निश्च सप्तजिह्वः सहस्रपात् सनातनतमसृग् पेशयो जगिनाम्बरः शक्तिमान् शङ्खभिन्नाथः कदा पद्मराङ्गीहो निर्विकल्पश्च चित्रूपो कोवीरसाध्वसः सनातनः सहस्राक्षः शर्मोतीर्धनप्रभः हृत्पुण्डरीकशयनः कठिनो द्रव एव च ग्रो गृहपतिः श्रीमान् समर्थो नृणाशनः अधर्म शत्रुरक्षोघ्नः पुरुहूतः पुरुश्रुतः ब्रह्म गर्भो बृहद् गर्भो धर्मधेनुर्धनागमः हिरण्यगर्भो ज्योतिष्मान् सुललाटः सुवक्रमः शिवपूजान्तः श्रीमान् भवानी प्रियकृद्विषी नरु नारायण हृश्यामः कपर्तः रुद्रः पशुपतिः सानुर्विश्वामित्रोऽघ्नेश्वरः मातामहो मातरिश्वा विरञ्चो विष्करश्रवाः अक्षोभ्यः सर्वभूतानाम् चण्डः सत्यपराक्रमः महा। वाल्खिल्यो महाकल्पः कल्पवृक्षः कलाधरः निराभस्तपनु मोघः परमलापहृत कबन्धमतनुतेभ्यः कम् ग्रीव शिवप्रियः शम्भु अनिलः सुनिष्पन्नः सुलभर्षिरात्मकः असंसृष्टो तिशूर प्रमाही पापनाशकृत वसुश्रवाताव्य प्रतप्तो ोल्पश्यामो ज्ञानस्कन्धो महात्युतिः पवित्रपादः पादः पापाहिः मणिपूरो नभो गतिः उत्तार्णो दुष्कृतिः दुर्हर्षो दुःसमुभयः अमृतेषो मृतमपुर्धर्मी धर्मः कृपाकरः धर्मो विवस्वानादित्यो योगाचार्यो भिवत्पतिः उदार्कीर्तिः उद्योगी वाङ्मयः सरसन्मयः नक्षत्रमालीना केशः स्वाधिष्ठानः षडाश्रयः चतुर्वर्गफलो वर्णिशक्तित्रयफलम् निधिः निर्व्याजो निर्व्यायोगेशो व्यामर्दनः श्रीवल्लभ शिवारम्भ शान्तिर्भद्रः समञ्जसः भूषयो भूतिकृतिर्भूषणो भूतवाहनः अकायो भक्तकायस्थः कालज्ञानी महावटुः परार्थवृत्तिः अचलो विवेक्तः श्रुतिसागरः स्वभावभद्रो मध्यस्थ संसारभयनाशः वेद्यों वैद्यों सर्वामर मुनीष सुरेन्द्र कर्ण कर्म कर्म्य भूख ध्येयो धुर्योधराशेषः सङ्कल्पः शर्वरीपतिः परमार्थगुरुर्वृद्धः कृतिराश्रवत्सलः विश्वुर्जिष्णुर्भुर्ववन्द्यो यज्ञेशो यज्ञपालकः प्रभाविष्वर्ग्रिष्णुश्च लोकात्मा लोकभावनः केशवः केशिः काव्यः कविः कारणकारणम् कालकर्ता कालशेषो वासुदेवः पुरुष्णुतः आदिकर्ता वराहर्ष माधौ मधुसूदनः नारायणो नरो हंसो विश्वसेनो जनादनः विश्वकर्ता महायज्ञो जो विश्वानुपुरुषोत्तमः वैकुण्ठ पुण्डली कृष्ण सूर्य सुराचितः नारसिंहो महाभीमो वक्रदर्शो न काम आदिदेवो जगत्कर्ता योगीशो वरुणध्वजः गोविन्दो गोपतिर्गुप्ता भूपतिर्भुवनेश्वरः पद्मनाभो ऋषिकेशो धाता धामोदर प्रभुः श्री त्रैलोकेशो ब्रह्मेशः प्रीतिवर्धनः वामनुष्करमनु गोविन्दो गोपवल्लभः भक्त्र प्रियोच्छितः सत्यः सत्यकीर्तिधृतिः श्रुतिः कारुण्यः कर्मो व्यासः पापः शान्तिवर्धनः सन्न्यासी शास्त्रतत्त्वज्ञो मन्दलाद्रिकेतनः बदरीनिलयः शान्तस्तपस्वी वैद्युतप्रभः भूतावासो गुहावासः श्रीनिवासः श्रेयः पतिः तपोवासो मुदावासः सत्यवासः सनातनः पुरुषः पुष्करः पुण्यः पुष्कराक्षो महेश्वरः पूर्णमूर्तेः पुराणस्य पुण्यः प्रीतिवर्धनः शङ्खे चक्रे गणेशाङ्गीलाङ्गली मुस्रीहली कीर्तिकुण्डली हारी मेखली कवचिध्वजी योधा चेता महावीर्यः शत्रुमेच्छत्रुतापनः शास्ता शास्त्रतः शास्त्रं शङ्करः शङ्करस्तुतः सारथे साकुटः स्वामी साम् वेदप्रियः समः सह सहकः शक्तिः सम्पूर्णाङ्कः समृद्धिमान् स्वर्गतः कामकः श्रीतः कीर्तिलोकीर्तिनाशनः मोक्षतः पुण्डरीकाक्षः क्षीराभ्ये कृतकेतनः सर्वात्मा सर्वलोकेशः प्रेरकः पापनाशनः सर्वव्यापी जगन्नाथ सर्वलोकमहेश्वरः सर्वस्थित्यन्तकृत्येव सर्वलोकसुभामः अक्षयः शाश्वतोऽनन्तः क्षयवृद्धिर्वर्जितः लेलेपो निर्गुणः सूक्ष्मो निर्विकारो निरञ्जनः सर्वोपाधिनिर्मुक्तः सत्तामात्रव्यवस्थितः अधिकारी विभुर्नित्यः परमात्मा सनातनः अचलो निर्मलो व्यापी नित्यतृप्तो निराश्रयः श्यामो युवालोहिताक्षोदीतास्यो निरभाषाः आजान् बाहुः सुमुख सिंहस्कन्धो महाभुजः सत्यवान् गुणसम्पन्नः स्वयम् तेजा कालात्मा भगवान् कालः कालचक्रप्रवर्तकः नारायणः परम् ज्योतिः परमात्मा सनातनः विश्वशृङ्गविश्वगोता च विश्वभोक्ता च शाश्वतः विश्वेश्वरो विश्वमूर्तिर्विश्वात्मा विश्वभामनः सर्वभूतश्रेच्छान्तः मनः सर्वेश्वरेश्वरः सर्वः सीमानाश्रयवक्तः सर्वगः सर्वभूतेशः सर्वभूताश्रयस्थितः आभ्यन्तरस्थस्तमः सेतानारायणः परः अनानिधनः सृष्टा प्रजापतिपतिर्हरिः नरसिंहो ऋषि केशः सर्वात्मा सर्वदृक्वशी जर्तर्तस्तुथश्चैव प्रभुर्णीता सनातनः कर्ता धाता विधाता च सर्वेषाम् प्रभुरीश्वरः सहस्रमूर्तिर्विश्वात्मा विष्णुर्विश्वभृत्ययः पुराणपुरुषः षष्टा सहस्राक्षसहस्रपात् तत्त्वम् नारायणो विश्ववासुदेवः सनातनः परमात्मा परम् ब्रह्म सच्चिदानन्दविग्रहः परम् ज्योतिः परम् नाम पराकाशः परात्परः अच्युतः पुरुषः कृष्णः शाश्वतः शिव ईश्वरः नित्यः सर्वगतः साणुः उग्रः साक्षी प्रजापतिः हिरण्यगर्भः सविता लोक रामः श्रीमान् महाविष्णुर्जेष्णुर्देवहितावहः तत्त्वात्मा तारकम् ब्रह्म शाश्वतः अकारवाच्यो भगवान् श्रीभोलीलापतिः पुमान् सर्वलोकेश्वरः श्रीमान् सर्वज्ञः सर्वतोमुखः स्वामी सुशीलः सुलभः सर्वज्ञः सर्वशक्तिमान् नित्यः सम्पूर्णकामश नैसर्गिकसुभेत्सुकी कृपापीयूषभिश्च शरण्यः सर्वदेहिनाम् श्रीमन्नारायणस्वामी जगताम्पेश्वरः श्रीशः शरण्यो भूतानां संस्कृताभीश्यदायकः अन्तः श्रीपतिरामो गुणभृन्निर्गुणः इति श्रीयानन्दरामायणे वाल्मीकि श्रीरामसहस्रनामस्तोत्रम् सम्पूर्णम्